भाई सर्व शुभाय भवतु सर्व शुभाय भवतु सर्व शुभाय भवतु सर्व मंगल मांगल्ये शुभ नारायण नमस्कृत्य प्रीत्यादि पूज्य सुरासुरी गणाधिपते नमः। ओम गणनाथा गणपति हवामहे प्रियंता प्रियंपति हवामहे निधिनाथा निधिपति हवामहे वसमाम। ओम गण वरुणाय नमः वरुणमा वाहि वरुणाय अत्र चालू चालू खाली चालू गणपति नमः गणपति आह्वयामि गणपति त्रयवच वरुणाय नमः वरुणाय आह्वयामि वरुणाय त्रयवच। आदि सकलीकरण अवगुण्ठन परिगृह्णानि। ओम गणपति अर्घ्यं गणपते नमः गणपते द्वाविंश देवताभ्यं नमः गणपते द्वाविंश देवताभ्यः स्वाहा गणपते द्वाविंश देवताभ्यः स्वाहा गणपते द्वाविंश देवताभ्यो गन्धं नमः। गणपति आदि पुष्पाणि धूप स्वाहा दीप स्वाहा अधिपति प्राप्ते आचमनं स्वधा। ओम वीक्षण पृष्ठोत्सव ताडं चावकुठं धेनु मुद्रामाह मुद्रां द्रव्य शुद्धिं प्रकृतितां। ओम गणपतये नमः विदं वरुणाय नमः विदं दासवासनार्थनमग्रं ग्रामतास्तनमग्रं स्वाहा अपनाय स्वाहा प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा आचमनं स्वधा। ओम आयुर्देहि जसोदेहि ओम आयुर्देहि जसोदेहि श्रम देहि तुमे वाचं पुत्र पुत्रं वपुत्रं चं देहि मे गणनायक दश लग्न स्थिति मेघा सिन्धु सागर निमग्ना कखैक्ष समुद्रं तोराते आत्मने नमाम्यहं सज्ज सोमराकाग्यं चैवं शुक्रं ग्राहव्य केतुरोते प्रयच्छन्तो ममायुर्वरद्यं घृत्यम् इन्द्राग्निजमनैरुतं वरुणनीलं धनाधीपं शङ्करपद्मजनितमनन्तपातुवं सद्या तने श्रीनमस्तु।